अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। देशः परिपालयति भारतरत्न विभूषितस्य डॉक्टर भीमराव अम्बेडकर वर्यस्य 133तमीं जयन्तीं संसद भवन परिसरं समेत्य सकले अपि देशे बाबा साहेब वर्यस्य स्मरणे समायोजिताः भवेयुः विशेष प्रार्थना सभाः। प्रधानमन्त्रिणः नरेन्द्र मोदिनः उत्तरप्रदेश उत्तराखण्ड यात्रा अद्य दिल्ली देहरादून इकोनॉमिक कॉरिडोर इत्येतस्याः कुर्यात् असौ उद्घाटनम्। विकासपरेण कार्यक्रमेण आजीविकावसर पर्यटन क्षेत्रस्य स्यात् समुन्नतिः। बिहार राज्ये नातिचिरम् एव भविष्यति नव मुख्यमन्त्रिणः घोषणा। नीतीश कुमारः प्रदद्यात् स्वपदात् त्यागपत्रम्। अद्य सायं भाजपा इत्येतस्य विधायकदलस्य उपवेशने भवेत् नवनामचयनम्। एलपीजी इति वातीन्धन संभृतं वाहनम् अद्य प्राप्नुयात् भारतम्। पश्चिम एशिया घटनाक्रमे केन्द्र प्रशासनस्य सूक्ष्म दृष्टिः। तावत् नागरिकाणां सुरक्षोर्जापूर्तिः अस्ति प्राथमिकता। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः पुनः उक्तवान्, ईरान देशः न कदापि प्राप्स्यति परमाणुवास्त्रम्। समारब्धं स्ट्रेट ऑफ होर्मुज़ इत्यतः सम्प्रेष्यमाणानां जलपोतानां नियन्त्रणम्। तावत् ईरान देशेन प्रदत्ता कठोर कार्याचरणपरा सञ्चेतना। क्रीडावार्तायां भारतस्य गौरव श्रीमन्त झाः नॉर्वे पैरा आर्मेर्स्लिंग इत्याख्यायां प्रतियोगितायां विजितवान् स्वर्णपदकम्। गौरवेन दिवंगतायै आशा भोसले वर्यायै समर्पितवान् स्वकं स्वर्णपदकम्। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य उत्तरप्रदेश उत्तराखण्ड प्रवासं कुर्यात्। अत्रान्तरे प्रधानमन्त्री मोदी देहरादून नगरे दिल्ली देहरादून इकोनॉमिक कॉरिडोर इत्येतस्याः वीथिकायाः उद्घाटनं कुर्यात्। 13,200 किलोमीटर मिता सुदीर्घा एषा वीथिका भूयोऽपि 12,000 कोटि मूल्यव्ययेन विकसिता अस्ति। एतेन परियोजना माध्यमेन दिल्लीतः देहरादून स्थलमध्ये यात्राकालः केवलं सार्धद्विहोरात्मकः भविष्यति। अवधेयं यत् क्षेत्रस्य संवेदनशीलतां, समृद्ध जैवविविधताम् अथ वन्यजीवानां ध्यानपुरस्सरं दिल्ली देहरादून इकोनॉमिक कॉरिडोर इत्येषा वीथिका सविशेषं निर्मिता अस्ति। एतेन दिल्ली देहरादून मध्ये पर्यटनं संवर्धिष्यते अथ आजीविकायाः नवावसराः अपि उद्घाटिताः भविष्यन्ति। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी गतदिने नवदिल्ल्याः विज्ञानभवने समायोजितं नारीशक्ति वन्दन सम्मेलनं सम्बोधितवान्। एतस्मिन् कार्यक्रमे प्रशासन, शिक्षा, विज्ञान, खेलोद्यमिता सदृशानां क्षेत्राणां प्रख्याताः महिलाप्रतिनिधयः सहभागितां कृतवत्यः। एतत् सम्मेलनं विकसित भारत एट 2047 इत्येतस्य दिशि महिलानां भूमिकाविषये आधृतम् आसीत्। सम्मेलने प्रधानमन्त्री मोदी कथितवान् यत् देशस्य विकासयात्रायां नारी शक्ति वन्दनाधिनियमः भारतस्य 21 शताब्द्याः बृहत्तमेषु निर्णयेषु अन्यतमः निर्णयः भवेत्। असौ अग्रे कथितवान् यत् वर्तमाने समये राष्ट्रपतिपदात् वित्तमन्त्रिपदं यावत् सर्वेषु अपि महत्वपूर्णेषु पदेषु महिलाः एव कार्यभारं सम्भालयन्तः सन्ति। राष्ट्रपति से लेकर प्रधानमंत्री तक महिलाएं जहां भी रही हैं, उन्होंने अपनी अलग लेगेसी बनाई है। इस समय भी हमारे देश में राष्ट्रपति जी से लेकर वित्त मंत्री तक ऐसे अहम पद महिलाएं ही संभाल रही है। उन्होंने देश की गरिमा
और गौरव दोनों को बढ़ाया है। तत्रैव नारीशक्तिवन्दन सम्मेलने निजविचारान् प्रकाशितवती केन्द्रीय महिला बालविकासमन्त्रिपदासीना अन्नपूर्णा देवी नारीशक्तिवन्दनाधिनियमं मातृशक्तेः वर्षाणां संघर्षसाधनायाः लोकतान्त्रिकसिद्धित्वेन प्रतिपादितवती। अन्नपूर्णा देवी प्रधानमन्त्रिणः नरेन्द्रमोदिनः संकल्पं प्रशंसितवती अथ उक्तवती यत् एषः अधिनियमः महिलानां सामर्थ्यात्मसम्मान लोकतान्त्रिकसहभागितां सुनिश्चेतुं युगान्तरकारी परिवर्तनत्वेन अस्ति। तावत् दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता अपि विज्ञानभवने आयोजितं नारीशक्तिवन्दनसम्मेलनं सम्बोधितवती अथ महिलानाम् उत्कर्षतायै प्रधानमन्त्रिणः संकल्पं प्रशंसितवती। रेखा गुप्ता सविशेषं प्रतिपादितवती यत् संसदि विधानसभायां च प्रतिशतं 33% आरक्षणेन देशस्य नीतिषु महत्वपूर्णेषु निर्णयेषु च महिलानां साक्षात् सहभागिता सुनिश्चिता भविष्यति। ये बिल जिससे विधानसभा में पार्लियामेंट में 33% महिलाओं को आरक्षण देने का आपका ये निर्णय आपका विजन दिखाता है, जो केवल देश में डेवलपमेंट नहीं, वुमेन लेड डेवलपमेंट, जिसके माध्यम से देश के निर्णयों में, देश की नीतियों में अब देश की महिलाएं अपनी सहभागिता कर सकती हैं। अद्य सम्पूर्णः अपि देशः भारतीय संविधानस्य निर्मातुः भारतरत्न इत्युपाधिभूषितस्य डॉक्टर भीमराव अम्बेडकर वर्यस्य 33अधिकैकशततमीं जयन्तीं परिपालयति। डॉक्टर भीमराव अम्बेडकर वर्यस्य योगदानं न केवलं संविधानं यावत् सीमितम् आसीत्, प्रत्युत असौ समाजे समानता न्याययोः आधारशिलां स्थापयितुं स्वकं जीवनं समर्पितवान्। असौ शिक्षायाः महत्त्वं प्रतिपादयन् वञ्चितवर्गेभ्यः उन्नतमार्गान् प्रशस्तवान् आसीत्। तस्य च जीवनम् अद्यापि कोटिशः युवभ्यः प्रेरणायाः स्रोतत्वेन विराजते। तावत् संसद् भवन परिसरं समेत्य सकले अपि देशे बाबा साहेब वर्यस्य स्मरणे विशेष प्रार्थना सभाः समायोजिताः भवेयुः। बिहार राज्ये नवस्य मुख्यमन्त्रिणः चयनं समाश्रित्य राजनीतिकक्रियाकलापाः तीव्रीभूताः, यतः तत्र नीतीशकुमारः मुख्यमन्त्रिपदात् त्यागपत्रं प्रदद्यात्। अत्र क्रमे विधायकदलस्य नेतुः निर्वाचनार्थं भाजपा इत्येतस्य विधायकदलस्य उपवेशनम् अद्य समाहूतमस्ति। तावदेतस्मिन् उपवेशने केन्द्रीय पर्यवेक्षकत्वेन केन्द्रीयमन्त्री शिवराज सिंह चौहानः अपि उपस्थितः भवेत्। केन्द्रीय गृहमन्त्री अथ भाजपा इत्येतस्य दलस्य वरिष्ठः नेता अमित शाहः पश्चिम वर्धमान क्षेत्रे जनसभां सम्बोधितवान्। अत्रान्तरे असौ ममता प्रशासनम् आलक्ष्य वाक्प्रहारं कृतवान्। असौ कथितवान् यत् यदि वयं पश्चिम बंगाल राज्यम् अवैध प्रवेशकं मुक्तं कर्तुम् इच्छामः तर्हि राज्यम् एतत् टीएमसी इत्येतस्य शासनस्य निष्कासनम् आवश्यकं भविष्यति। तत्रैव रक्षामन्त्री राजनाथ सिंहः ह्यः स्वीये संसदीय क्षेत्रे लखनऊ नगरे सांसद खेल महाकुंभ इत्याख्यस्य क्रीडायोजनस्य उद्घाटनं कृतवान्। त्रिदिवसात्मकस्य एतस्य खेलकार्यक्रमस्य आयोजनं लखनऊ नगरस्य केडी सिंह बाबू इत्येतस्मिन् क्रीडाङ्गणे भवति, यत्र खेलमहाकुम्भे एतस्मिन् एथलेटिक्स्, फुट्बाल्, वालीबाल्, ताइक्वाण्डो, बास्केट्बाल् सदृशाः प्रतियोगिताः सम्मिलिताः सन्ति। एतस्मिन् अवसरे रक्षामन्त्री प्रतिपादितवान् यत् समाजे क्रीडायाः अथ क्रीडकानां स्थानम् अवसरसमन्वितं भवेत् इत्यस्ति अस्माकं लक्ष्यम्। होर्मुज़् इत्याख्यस्य स्थले संयुक्तराज्य अमेरिका ईरान देशयोः मिथः जायमाने संघर्षमध्ये भारताय सुखावहा सूचना समागता अस्ति। भारतीय ध्वज संवलितः एलपीजीटी वातीन्धन संभृतः जगविक्रम इत्याख्यः जलपोतः होर्मुज़् इत्येतस्मात् क्षेत्रात् अद्य भारतं प्रति समागच्छेत्। भूयोपि 420,000 मीट्रिक टन मितं यावत् एलपीजीटी वातीन्धनम् आधृत्य अयं जलपोतः अद्य काण्डला जलपोतस्थानकं प्राप्नुयात्। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः पुनः उक्तवान् यत् ईरान देशः न कदापि परमाणुवास्त्रं प्राप्स्यति।
तत्रैव स्ट्रेट ऑफ होर्मुज़ इत्यतः सम्प्रेष्यमाणानां जलपोतानां नियन्त्रणं तावत् अमेरिकादेशेन समारब्धम् अस्ति। तावत् एतन्मध्ये ईरान देशेन कठोरकार्याचरणपरा सञ्चेतना अपि प्रदत्ता। नवदिल्ली स्थितेन श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयेन YTA योगतन्त्रामागम संस्थायाः च सहयोगेन तन्त्रागम विषये एका अन्ताराष्ट्रिया संगोष्ठी समायोजिता। एतस्यां संगोष्ठ्यां प्रतिष्ठिताः विद्वांसः, शोधकर्तारः, साधकाः च सहभागितां समाचर्य प्राचीन भारतीय ज्ञानपरम्परायाः दार्शनिक व्यावहारिकायामेषु गहनं विचारविमर्शं कृतवन्तः। संगोष्ठ्याः उद्घाटनसत्रे सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य पूर्वकुलपतिः अथ पद्मश्रीत्याख्येन सम्मानेन सम्मानितः प्रोफेसर अभिराज राजेन्द्र मिश्रः मुख्यातिथित्वेन उपस्थितः आसीत्। असौ तन्त्रागम साहित्यस्य बौद्धिक गम्भीरताम् अथ सांस्कृतिक महत्त्वं वर्णयन् कथितवान् यत् तन्त्रागम ग्रन्थाः भारतीय दार्शनिक परम्परायाः अमूल्यरिक्थत्वेन सन्ति। एतेषां समकालीने शैक्षणिक विमर्शे प्रासंगिकता निरन्तरं संवर्धमाना अस्ति। तन्त्रागम साहित्यं मानव मनसः गम्भीरावबोधनं, प्राचीन ऋषीणाम् अनुभवजन्य ज्ञानं च प्रकटीकरोति। तत्रैव तन्त्रागम विषये आयोजितायाम् अन्ताराष्ट्रिय संगोष्ठ्यां श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरली मनोहर पाठकः आगम निगम तन्त्राणाम् अवधारणानां व्याख्यां कुर्वन् उक्तवान् यत् आगमग्रन्थाः प्राचीन ज्ञानतत्त्वावबोधने सहायकाः सन्ति। तत्रैव कार्यक्रमस्य अध्यक्षः YTA योगतन्त्रागम संस्थायाः प्रमुखः स्वामी परमानंद तीर्थः तन्त्रागम परम्पराणां वैश्विक प्रासंगिकता विषये कथितवान् यत् एषा परम्परा आध्यात्मिक ज्ञानस्य आधुनिक जीवनेन समं सन्तुलनं समाचर्य आन्तरिक रूपान्तरणस्य मार्गं प्रशस्तं करोति। असौ तन्त्रागमस्य संस्कृतग्रन्थानां व्यापकं प्रचारप्रसारस्य आवश्यकतायां बलं प्रदत्तवान्। विश्वविद्यालयस्य व्याकरण विभागस्य आचार्यः प्रोफेसर रामसलाही द्विवेदी प्रतिपादितवान् यत् तन्त्रागम परम्परा विभिन्नेषु ग्रन्थेषु शिवशक्तिपरकस्य दिव्यसंवादस्य रूपेण अस्ति। अतः साधकैः आगमग्रन्थानाम् अध्ययनं कर्तव्यम्। एते ग्रन्थाः मानवचेतनायाः उत्कर्षतायै सहायकाः भवन्ति। संगोष्ठ्यां विभिन्न विश्वविद्यालयेभ्यः समागताः विद्वांसः कुलार्णवतन्त्र, विज्ञान भैरवतन्त्र, योगिनी हृदयतन्त्र, प्रपञ्चसारतन्त्र इत्यादि पवित्र ग्रन्थानां महत्त्वं प्रकाशितवन्तः। संगोष्ठ्याः समापनसत्रे प्रतिभागिभ्यः प्रमाणपत्राणि वितरितं गतानि। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।